ॐ श्री गुरुभ्यो नमः। हरिः ॐ आनो दिवो बृहतः। ॐ आनो दिवो बृहतः। ॐ आनो दिवो बृहतः। पर्वतादा सरस्वती पर्वतादा सरस्वती पर्वतादा सरस्वती यजतागं तु यज्ञं यजतागं तु यज्ञं यजतागं तु यज्ञम् अवं देवी जुजुषाणा अवं देवी जुजुषाणा अवं देवी जुजुषाणा घृताचि शग्मान्नो घृताचि शग्मान्नो घृताचि शग्मान्नो वाचमुषति शृणोतु वाचमुषति शृणोतु वाचमुषति शृणोतु पावीरवी कन्या पावीरवी कन्या पावीरवी कन्या चित्रायुः सरस्वती चित्रायुः सरस्वती चित्रायुः सरस्वती वीरपत्नीधिजन्धात् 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 नाभिरच्छिद्रगुं शरणगुं नाभिरच्छिद्रगुं शरणगुं नाभिरच्छिद्रगुं शरणगुं सजोषादुराधर्षं गृणते सजोषादुराधर्षं गृणते सजोषादुराधर्षं गृणते शर्मयगुं सत् शर्मयगुं सत् शर्मयगुं सत् इमा जुह्वाना युष्मदानमोभिः इमा जुह्वाना युष्मदानमोभिः इमा जुह्वाना युष्मदानमोभिः प्रतिस्तोमगुं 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 सरस्वती जुषस्व सरस्वती जुषस्व सरस्वती जुषस्व तव शर्मन् तव शर्मन् तव शर्मन् प्रियतमे दधानाः प्रियतमे दधानाः प्रियतमे दधानाः उपस्थयाम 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 शरडन्न वृक्षं शरडन्न वृक्षं शरडन्न वृक्षं यस्ते स्तनः यस्ते स्तनः यस्ते स्तनः शशयो यो मयो भोः शशयो यो मयो भोः शशयो यो मयो भोः येन विश्वा पुष्यसि वार्याणि येन विश्वा पुष्यसि वार्याणि येन विश्वा पुष्यसि वार्याणि यो रत्नधा यो रत्नधा यो रत्नधा वसुविद्यस्वदत्रः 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 सरस्वती तमिह धातवेकः सरस्वती तमिह धातवेकः सरस्वती तमिह धातवेकः सरस्वत्यभिनो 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 ने शिवस्यः ने शिवस्यः ने
देवस्यः मापस्फरीः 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 पयसा मान आधक पयसा मान आधक पयसा मान आधक जुषस्वनः सख्या जुषस्वनः सख्या जुषस्वनः सख्या वेश्या च वेश्या च वेश्या च मात्वत्क्षेत्राणि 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 अरणानि गन्मा अरणानि गन्मा अरणानि गन्मा यगुं शुष्मेभिः यगुं शुष्मेभिः यगुं शुष्मेभिः बिसखायिवारुजत् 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 सानुगिरीणां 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 तविषभिरोर्मिभिः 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 पारावदघ्निमवसे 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 सुवृत्तिभिः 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 सरस्वतीमा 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 विवासेमधीतिभिः विवासेमधीतिभिः विवासेमधीतिभिः